శ్రీ మహాగురవే నమ శ్రీ సీతారామాభ్య నమ ఇరువది మూడవ సర్గ రాక్షస స్త్రీలు సీతకు నచ్చజెప్పుటకు ప్రయత్నించుట ఇుక్ మైథిలీ రాజారాన సంధిశ్య సంశ్యతర్వా రాక్షసీని జగామహ निष्क्रान्ते राक्षसेन्द्रे तु पुनरन्तः राक्षस्य भीमरूपास्ताः सीतां समभिदुद्रुवुः ततः सीतामुपागम्य राक्षस्यः क्रोधमूर्छिताः परं परुषया वाचा वैदेही मिदमब्रुवन् पौलस्त्यस्य वरिष्ठस्य रावणस्य महात्मनः दशग्रीवस्य भार्या त्वं सीतेन बहुमन्यसे ततस्वेकजटा नाम राक्षसी वाक्यमब्रवीत् आमन्त्र्य क्रोधताम्राक्षी सीतां करतलोदरीम् प्रजापतीनां षण्णां तु चतुर्धो यः प्रजापतिः मानसो ब्रह्मणः पुत्रः पुलस्त्य इति विश्रुतः पुलस्त्यस्य तु तेजस्वी महर्षिर्मानसुतः नाम्ना सविश्रवा नाम प्रजापतिसमप्रभः तस्य पुत्रो विशालाक्षी रावणः तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि मयोक्तं चारु सर्वाङ्गी वाक्यं किं नानुमन्यसे ततो हरिजटा नाम राक्षसी वाक्यमब्रवीत् विवत्य नयने कोपात् मार्जारसदृशे क्षणाः येन देवास्त्रयस्त्रिंशत् देवराजश्च निर्जिताः तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि ततस्तु प्रघसा नाम राक्षसी क्रोधमूर्छिता वर्त्सयन्तीतधाघोरम् इदं वचनमब्रवीत् वीर्योत्सिक्तस्य सूरस्य सङ्ग्रामेष्वनिवर्तिनः बलिनो वीर्ययुक्तस्य भार्या त्वं किं न लप्स्यसे प्रियां बहुमतां भार्यां त्यक्त्वा राजा महाबलः सर्वासां च महाभागां त्वामुपैष्यति रावणः समृद्धं स्त्रीसहस्रेण नानारत्नोपशोभितम् अन्तःपुरं समुत्सृज्य त्वामुपैष्यति रावणः अन्या तु विकटा नाम राक्षसी वाक्यमब्रवीत् असकृद्देवता युद्धे नागन्धर्वदनवाः निर्जितास्समरे येन ना सते पार्श्वमुपागतः तस्य सर्वसमृद्धस्य रावणस्य महात्मनः किमद्य राक्षसेन्द्रस्य भार्यात्वं नेच्छसे धमे ततस्तु दुर्मुखी नाम राक्षसी वाक्यमब्रवीत् यस्य सूर्यो न तपति भीतो यस्य च मारुतः न वाति किं त्वं तस्य न तिष्ठसि च तरव मुमुचुर्यस्य वैभयात् शैलाश्च शुभ्रुपानीयम् जलदाश्च यदेच्छति तस्य नैरृतराजस्य राजराजस्य भामिनि किं त्वं न कुरुषे बुद्धिं भार्यार्धे रावणस्य हि साधुते तत्त्वतो देवि कथितं साधुभामिनि गृहा सुस्मिते वाक्यं। अन्यधान भविष्यसि इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे त्रयोविंशत्सर्गः